समानमहरन् मधुमानिनीन रोमोत्सवो मम यदङ्घ्रिविटङ्किताय तयोरेवं कथयतो पृथ्वीधर्मयोस्तदा परीक्षिज्जन्मराजर्षि प्राप्तः देवप्राचीं सरस्वतीं। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे पृथ्वीधर्म संवादो नाम षोडशोऽस्वः। श्रीबालकृष्णर्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओं नमो भगवते वासुदेवाय। सूतुवाच तत्र गोमिथुनं राजा हन्यमानमनाथमद्दण्डहस्तं च विश्लं ददृशे निपलाञ्छनं वृषं मृडालधवलं हेहन्तमिव बिभ्रतं वेपमानं पदैकेन सीदन्तीं शूद्रताडिदं गां चाधर्मदुघां दीनं भृशं शूद्रपदाहतं विवत्सा साश्रुवदनं क्षमां यदसमिच्छतिं प्रच्छरथमारूढा कर्तस्वरसपर्शितं मेघगम्भीर्या वाचा समारोपितकार्मुका कस्त्वं मच्छरणे लोके बद्धांस्य बलान् बलि नरदेवोऽसि वेषेण नटवत्कर्मणाद्विजः यस्त्वं कृष्णे गते दूरं सह गाण्डीवधन्वना शोच्यस्य शोचन् रहसि प्रहरन् वधमर्हसि त्वं वा मृडालधवलः पादन्यूनं पदाचरन् विषरूपेण किं कश्चित् एवो नः परिखेदयन्नाजातु पौरवेन्द्राणां दोर्दण्डपरिरम्भिते भूतले पुंसन्ते स्विना ते प्राणिनां शुचः मा सौरभेयानुशोचो वेतुः ते वृषलाद्भयं मा रोदिदम्बभद्रं ते खलानां मयि शास्त्री यस्य राष्ट्रे प्रजा सर्वस्त्रस्यन्ते साधुभिः तस्य मत्तस्य नश्यन्ति कीर्तिरायुर्युवको गतिः एष राज्ञां पुरोधर्मो ह्यर्ता नामार्तिनिग्रह अत एनं वदिष्यामि भूतद्रुह्यमसत्तमं को वृतश्च तत्पदास्त्रीन् सौरभेत्य चतुष्पदां मा भूमस्तादृशां राष्ट्रे राज्ञां कृष्णानुवर्तिनाम् आख्याहि विषभद्रं वः साधूनां कृतागसाम् आत्मवैरूप्यकर्तारं पार्थानां कीर्तिदूषणं जनेनागस्य घं युञ्जन् सर्वतोस्य च महद्भयं साधूनां मद्भद्रमेव स्यात् साधुवदमने साधुदमनेन कृते अनागस्त्विह भूतेषु यः आगस्केन हङ्कुश आहर्तास्मि भुजं साक्षात् धनवत्यस्यापि सङ्गतम् अहो राज्ञो हि परमो धर्मः स्वधर्मस्थानुपालनं शास्तोन्यात् यथा शास्त्रमनाथापथ शासतोन्यात्वथा शास्त्रमनापद्युत्पथानिह धर्म उवाच एतद्वः पाण्डवेयानां युक्तमार्ता भरं वचः येषां गुणगणैः कृष्णो दौत्यादौ भगवान् मुकृतः न वयं क्लेशबीजानि यतः स्युः पुरुषर्षभ पुरुषं तं विजानीमो वाक्यभेदमिहोहितः केचिद् विकल्पवशना आहुरात्मानमात्मना दैवमन्ये परं परे काले दैवमन्यं परे धर्म स्वभावमपरे प्रभुम् अप्रतर्कतनिर्देश्य दैतिकेष्वपि निश्चयः अत्रानुरूपं राजस्य विस्मृश्य स्वमनीषया सूत उवाच एवं धर्मे प्रवदति सा सम्राट् द्विजसत्तमः समाहितेन मनसा विखेदा परिचष्टतं राजोवाच धर्मं ब्रवीषि धर्मज्ञ धर्मोऽसि विश्वरूपधिक यदा धर्मगतः स्थानं सूचकस्यापि सद्भवेत् अथवा देवमायां नूनं गति रगोचरः चेदसा वचसस्यापि भूतान्मितिश्चयः ततः शौचं दयः सत्यमिति तदा कृताः अधर्मस्त्रयीजो भग्नाः स्मयसङ्गमदैस्तव इदानीं धर्मपादस्ते सत्यं निर्वर्तिते यथा तं जिघृच्छेद धर्मो यमनेत्रेणैधितः कलिः इयं च भूर्भगवता न्यासितोरुभया सति श्रीमद्भिस्तत्पदन्यासै सर्वथा कृतकौतुकाः शोचन्त्याश्रुकलः साध्वी दुर्भगे वो जिताधुना ब्रह्मण्यान् व्याजा शूद्रा भोच्यन्ति मामिति इति धर्मं महीं चैव शान्तयित्वा महारथा निशातमादते खड्गं कलये धर्महेतवः तं जिघांसुमभिप्रेत्य विहाय नृपलाञ्छनो तत्पादमूलं शिरसा समगात् भयविह्वलः पतितं पादयोर्वीर कृपयादीन चेत् वत्सलः शरण्यो नावधीत् श्लोके आह चेदं हसन्निव राजोवाच न ते गुडाकेश यशोधराणां बद्धाञ्जलैर्वै भयमस्ति किञ्चित् न वर्तितव्यं भवता कथञ्चन क्षेत्रे मदीये त्वं धर्मबन्धु त्वं वर्तमानं नरदेवदेहे स्वनो प्रवृत्तो यमधर्मपूगा लोभो नृतं चौर्यमनार्यमङ्घो ज्येष्ठा च माया कलहश्च दम्भा न वर्तितव्यं तद्धर्मबन्धो धर्मेण सत्येन च वर्तितव्ये ब्रह्मा वर्ते यत्र यजन्ति यज्ञे यज्ञेश्वरं यज्ञवितान् विज्ञः यस्मिन् हरिर्भगवानिज्यभावान् इज्जामूर्तिर्यजतां संतनोति कामान् मोघान् स्थिरजङ्गमानामन्तर्बहिर्वायुर्वै स आत्मा श्रुत्वाच
परीक्षितैव ममाविष्टः स कलिर्जात वेपतुतमुद्यता सीमाहेदं दण्डपाणिर्मवोद्यतं कलिरुवाच यत्र क्वचन वत्स्यामि सार्वभौमास्तवाज्ञया लक्ष्ये तत्रापि त्वमात्तेषु सरासनं तन्मे धर्मवेतां श्रेष्ठस्थानं निर्देष्टुमर्हसि यत्रैव नियतो यत्स आतिष्ठस्तेऽनुशासनं सूतुवाच अभ्यर्थितस्तदा तस्मै स्थानानि कलये तदौ द्यूतं पान्नं स्त्रियः सूनुं यत्र धर्मश्चतुर्विधा पुनश्च याचमानाय जातरूपमदात् प्रभु ततो नृतं मदं कामं ऋजो वैरं च पञ्चमम् आमूनि पञ्चस्थानानि ह्य धर्मप्रभुवाकलि औत्तरेयेण दत्तानि न्यवशत्तन्निषेधेशकृते तथैतानि न सेवेत भूषु पुरुषः क्वचित् विशेषतो धर्मशीलो राजा लोकपतिर्गुरुः विशिष्य नष्ट त्रिपादं ततः शौचं दयामिति प्रतिसन्दध आस्वस्थ महिं च समवर्धयत स एष तद्धस्तत आसनं पार्थिवोचितं पितामहेनापवत्यस्तं राज्ञारण्यं विवेच्यत आस्ते अधुना स राजर्षि कौरवेन्द्रश्रियोल्लसन् गजाभय महाभागचक्रवर्ती विहृच्छव इत्थं भूतानुभावोय मभिमन्युसुतो नृपः यस्य पालितः श्रोणीं यूयं सत्रा यदीक्षितः जय जय श्रीमद्भागवते महापुराणे पारमहंस संहितायां प्रथमस्कन्धे कलिनिग्रहाणां सप्तदशोत्सवः श्रीबालकृष्णर्पणमस्तु कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओं नमो भगवते वासुदेवाय। ओं सूतुवाच यो वै दोर्ण्यस्य विप्लुष्टो मनामादुरुदते मितः अनुग्रहाय भगवता कृष्णस्य भूतकर्मणः ब्रह्मकोपोते तजस्तु तच्चिका प्राणविपुलात् न सम्मोहोरुभयाद् भगवत्या त्रिपितास्य उत्सृज्य सर्वथा सङ्गं जिज्ञाति विज्ञाताचित संस्थितिः वैयासिके जहुषस्यो गङ्गायां सं कलेवरं नोत्तमश्लोकवार्तानां जुष्टां तत्कथामृतं स्यात् सम्भ्रुवन्तकालेऽपि स्मरतां तत्पदाम्बुजं तावत् कलेर्न प्रभवेत प्रविष्टोऽपि ह्य सर्वतः यावदीशो महानुर्व्यामभिमन्यव एकराट यस्मिन्नहनिव तर्हि इव भगवानुत्सर्जगां तथैवेहायनानुवितो सावधर्म प्रभुवाकली नानुदोष्टिकलिं सम्राट सारंग इव सार्वभौम कुशलान्यासु सिद्ध्यन्ति ते नेतराणि कृतानि यत् किं नु बालेषु सूरेण कलिना धीरभीरुण अप्रमत्ता प्रमत्तेषु यो वृकोनिषु वर्तते उपवर्णितमेतद्वः पुण्यं पारिच्छितं मया वासुदेव कथोपेत माख्यान्नं यत् प्रेच्छतः यायः कथा भगवता कथनयोरुकर्मणः गुणकर्माश्रया पुंभिः संसेव्यस्तदा भूसुभिः श्रसय ऊचुः सूतजीवसमः सौम्या सासुतिर् सास्वतीर्विशदं यथा यस्त्वं संसति कृष्णस्य मर्त्यानामृतं हि नः कर्मण्यस्मिन्नश्वासे धूमधूम्रात्मनां भवान् अपाययति गोविन्दपादपदं पद्मासवं मधु तुल्यां लवेनामयिनासुरगं न पुनर्भवं भगवत्सङ्गसङ्गस्य मर्त्यानां किमुदासित को नाम तृप्येत् रसवित् कथायां महत्तमैकान्तपरायणस्य नान्तं गुणानामगुणस्य जन्मो योगेश्वरात्ये प्रभवावमुख्या तन्नो भवान् वै भगवत्प्रधानो महत्तमैकान्तपरायणस्य हरेरुदारं रचितरितं विशुद्धं शुश्रूषतां नो वितनोति विद्वान् स वै महाभागवतः परीक्षित् येन पवर्गाख्यमदभ्रबुद्धिः ज्ञानेन वैयासकिशब्दितेन भेजे मखगेन्द्राध्वजपादमूलं तन्नः परमपुण्यानामसंवृतार्थ माख्यानमत्यद्भुतयोगनिष्ठम् आख्याह्यनन्तचरितोपपन्नं पारिचितं भागवताभिरामं सूतुवाच अभो वयं जन्मभृतोऽद्यः स्म वृद्धानुवृत्त्यापि विलोमजाता दौस्कुल्यमाधिं विधिनोति शीघ्रं महत्तमानामभिधामयोग कुतः पुनर्गणतो नाम तस्य महत्तमैकान्तपरायणस्य योऽनन्तशक्तिर्भगवानन्तो महद्गुणत्वात् यमनन्तमाहु एतावतालं ननुसूचितेन गुणैरसंज्ञानतिसायनस्य हित्वेतरान् प्रार्थयतो विभूतिर्
यस्यांघ्रिरेणुं जुषतेन दिप्सो अथापि यत्पादनखावशिष्टं जगद्विरिञ्चापहतार्हणाम्भा शेषं पुनात्यन्ततमो मुकुन्दात् को नाम लोके भगवत्पदार्थः यत्रानुसक्तः सहसैव धीरा व्यपोह्य देहादिसङ्गमूढं व्रजन्ति तत्पादसहंसमन्यं यस्मिन्नहिंसोपशमः स्वधर्म अहं हिविष्टो यमडो भवद्वीराचच्छ आत्मा वगमोऽत्र यावन् नभा पतन्त्यात्मसमं पतत्रिणस्तथा समं विष्णुगतिं विपश्चितः एकदा धनुरुद्यम्य विचरन् मृगयां वने मृगाननु गतः श्रान्ता क्षुधितस्तिष्ठो भेषं जलाशयमजच्छाणः प्रविवेश तमाश्रमं ददर्श मुनिमासीनं शान्तं मीलितलोचनं प्रतिरुद्धेन्द्रियप्राणमनोबुद्धिमुपारतं स्थानत्रयात् परं प्राप्तं ब्रह्मभूतमविक्रियं विप्रकीर्णजटाच्छन्नं रौरवेणाजिनेन च शोष्यत्तत्तालुरुदकं तथा भूतमया च आलब्धृणभूम्यादिसम्प्राप्तासूर्णितः अवज्ञातमिवात्मानं मन्यमानशुकोपः अभूतपूर्वसहस्रच्छुत्तिभ्यामरितात्मनः ब्रह्मण्यं प्रत्यभूतब्रह्मन् मत्सरो मन्युरेव च सतुर्ब्रह्मऋषेरंसे गतासु मृगं रुषा विनिर्गच्छन्ति धनुष्कोट्या निधाय पुनमागमत एष किं निभृताशेष कर्णो मीलितेक्षणा मृषा समाधिरो राहोस्वित किं नु स्याच्छत्रबन्धुः तस्य पुत्रोति तेजस्वी विरहन् बालकोर्भकैराज्ञाघं प्रापितं तातं श्रुत्वा तदेदमब्रवीत् अहो अधर्मं पालानां भीम्नां बलिभुजामिव स्वामिन्यघं तद्यादासानां द्वारपानां सुनामिव ब्राह्मणे छत्रबन्धुर्भिः द्वारपालो निरूपितः स कथं तद्गृहे स्वस्थः सभाण्डं भोक्तुमर्हति कृष्णे गते भगवती शास्त्र युत्पथगामिनां तद्भिन्नसेतुनाद्याहं सास्मि पश्यत मे बलम् इत्युक्तो रोषताम्राक्षो वयस्यानि शिवालका कौशिक्यापवश्वस्य वाग्वज्रं विसृजः इति लङ्घितमर्यादां तच्छिकः सप्तमे हनि दङ्क्ष्यति स्म कुलङ्गारं चोदितो मे तदद्रुहं ततोभ्येत्यादृशं बालो गले सर्पकलेवरं पितरं वीक्ष्य दुःखार्तो मुक्तकण्ठोरुरोधः स वा आङ्गिरसो ब्रह्म श्रुत्वा सुतविलापनम् उन्मील्य शनकैर्नेत्रे दृष्ट्वा स्वांसेन्वितोरगं विसृज्य पुत्रं पप्रच्छ वत्स कस्माद्धिरोधसि केन वा ते अनविकृतमित्युक्ता सा निवेदयत् निशम्य सप्तमतदर्हरेन्द्रं सा ब्राह्मणो नात्मजमभ्यनन्दत् अहो बतांहो महदज्ञते कृता माल्पीयसे द्रोह उरुद्रमो धृता न वै निभिर्नरदेवं पराख्यं सम्मातुमर्हस्य विपक्वबुद्धे तत्तेजसा दुर्वेशहेण गुप्ता निन्दन्ति भद्राण्यकुतो भयः प्रजा अलक्ष्यमाणो नरदेवनाम्नि रथाङ्गपाणा वयमङ्गलोकः तदा हि चौरप्रचुरो विनङ्क्ष्यत्यरक्ष्यमाणो विवरूथवत्यक्षणात् तदद्यनः पापमुपैत्यनन्वयं न यन्नष्टनाथस्य वसोर्विलुम्पकात् परस्परं हन्ति सपन्ति विञ्जते पशून् श्रियोर्थान् पुरुदस्य भोजनः तदार्यधर्मस्य विलीयते नृणां वर्णश्रमाचार्ययुतस्त्रयीमयः ततोऽर्थकामाभिनिवेशितात्मनां सूनां कपीनामिव वर्णशङ्करः धर्मपालो नरपतिः सतु सम्राट् बृहच्छवः साक्षान् महाभागवतो राजर्षि है मेधयाटशुत्रश्रमयुतो दीनो नावैच्छस्मात् विवहति अपापेषु सुभित्तेषु बालेन पक्वबुद्धिना पापं कृतं तद्भगवान् सर्वात्मा क्षन्तुमर्हति तिरस्कृता विप्रलब्धा सप्तक्षिप्ता हता अपि नाश्य तत्प्रतिकुर्वन्ति तद्भक्ता प्रभोऽपि हि इति पुत्रकृताखेन सोऽनुतप्तो महामुनिः स्वयं विप्रकृतो राज्ञा नैवाहं तद्चिन्तयत् प्रायशः साधवो लोके परद्वन्द्वेषु न व्यथन्ति न हृष्यन्ति यद् आत्मगुणाश्रयः जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां प्रथमस्कन्धे विप्रशापोपलम्भनम् अष्टादशोत्सवः श्रीबालकृष्णर्पणस्तु कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओं नमो भगवते वासुदेवाय। महीपतिस्त्वत्तत्कर्मगर्ह्यं विचिन्तयन्नात्मकृतं सुदुर्मना अहो मया नीचमनाजवत्कृतं निरागसे ब्रह्मणि गूढतेजसि ध्रुवं ततो मे कृतदेवहेलना दुरत्ययं व्यसनं नातिदीर्घा ततस्तु कामं त्वगनिष्कृताय मे यतो न कुर्यं पुनरेव मद्दा अद्यैव राजं बलमिध्यकोशं प्रकोपितब्रह्मकुलानलो मे दहत्वभद्रस्य पुनर्न मे भूत्पापीयसिद्धिर्द्विजदेव गोभ्या सा चिन्तयन्नित्यमथा शृणो यथा मुनेः श्रुतोक्तो निरदितच्छकाख्या सा साधुमेन न चिरेण तच्छिकानलं प्रसक्तस्य विव्यक्तकारणम् अतो विहाय ममं च लोकं विमर्शितो हेतया विपुरस्तात् कृष्णाङ्घ्रिसेवा मधिमन्यमान उपाविशत्प्राय
ममर्त्यनाद्यां या वै लसच्छी तुलसी विमिश्य कृष्णाघ्रिरेण्वण्यभिकम्बुनेत्री पुनातिलोकानुभवयत्र शेषान् कस्तं न सेवेत मरिष्यमाण इति विवच्छिद्य स पाण्डवे यः प्रायोपवेशं प्रति विष्णुपद्याम् दध्यौ मुकुन्द्यङ्घ्रिमनन्यभावा मुनिव्रतो मुक्तसमस्तसङ्गा तत्रोपजग्मुः भूनं पुनानां महानुभावा मुनिः सशिष्यः प्रायेण तीर्थाभिगमापदेशे स्वयं हि तीर्थानि पुनन्ति सन्ता अत्रिर्वसिष्ठश्च वनः शरदवा नरेष्टनेमिर्भृगुरङ्गिराश्च पराशरोगादिसुतोऽथ रामा उतात्य इन्द्रप्रमदेद्मबाहौ मेधातिथिर्देवल आष्टिषेणो भारद्वाजो गौतमः पिप्पलादः मैत्रेय और्वः कवशः कुम्भयोनिर्द्वैपायनो भगवान् नारदश्च अन्ये च देवर्षि ब्रह्मर्षिवर्या राजर्षिवर्या अरुणादयश्च नानर्षेय प्रवरान् समेतान्नभ्यर्च्य राजा शिरसा ववन्दे सुखोपविष्टस्वतते सुभूयः कृता प्रणामः स्वचिकीर्षितं यत् विज्ञापयामास विविक्तचेता उपस्थितोऽग्रेऽभिगृहीतपाणि राजोवाच अहो वयं धन्यतमा नृपाणां महत्तमानुग्रहणीयशीला राज्ञं कुलं ब्राह्मणपादशौच दूराद्विशिष्टं बत गर्ह्यकर्म तस्यैव मेघस्य परावरेषु व्यासक्तचित्तस्य ग्रहेष्वभिः निर्वेदमूलो दुजोपशापरूपो यत्र प्रसक्तो भयमासु दत्ते तमोपयातं प्रतियन्तु विप्रा गङ्गा च देवी धितचित्तमीशे दुजोपशिष्टः कुकस्तच्छको वदसत्वलं गायति विष्णुगाथा पुनश्च भूयद्भगवन्तनन्ते रतिः प्रसङ्गाश्च तदाश्रयेषु महत्सु यां यामुपयामि सृष्टिं मैत्रस्तु सर्वत्र नमो दुजेभ्यः इति स्म राजाध्ववसाय युक्तः प्राचीनमूले सुकुशे सुधीरः उदङ्मुखो दक्षिणकूल आस्ते समुद्रपत्न्या स्वसुतान्यभारः एवं च तस्मिन् नरदेवदेहे देवे प्रायोपविष्टे दिवि देवसंज्ञा प्रशस्य भूमो व्यकरन् प्रसूनिर्मुदा मुहुर्दुन्दुभयश्च निर्धूमर्महर्षयो वै समुपागता ये प्रशस्य साध्वित्यनुमोदमानः ऊचुः प्रजानानुग्रहशीलसारा यदुत्तमश्लोकगुणाभिरूपं न वा इदं राजर्षिवर्यचित्रं भवत्सु कृष्णं समनुव्रतेषु यध्यासनं राज्यकिरीटजुष्टं सद्यो जहुर्भगवत्पार्श्वकामः सर्वे वयं तावदिह स्महेद्य कलेवरं यावदसौ विहाय लोकं परं विरजसकं विशोकं यस्यत्यघं भागवतः प्रधानः आश्रुत्य तदृशुगणवचः परीक्षित् समं मधुच्युद्गुरुवचाभ्यलीकम् अभाषतैनाभिनन्द्ययुक्तान् शुश्रूषमाणश्चरितानि विष्णोः समागतः सर्वत एव सर्वे वेदा यथा मूर्तिधरस्ति पृष्ठे नेहाथवा मूत्र च कश्चनार्थ ऋते परानुग्रहमात्मशीलं ततश्च वः पृच्छमिमं विपृच्छित् बिभ्रत्स विप्र इति कृत्यतायां सर्वात्मना प्रीयमाणश्च कृत्यं शुद्धं च तत्र मृषताभियुक्ता तत्र भगवद्भगवान् व्यासपुत्रो यदृच्छया गामट्यमानो नपेच्छः अलच्छलिङ्गो निजलाभतुष्टो वृतश्च बालैरवधूतवेशः त्वं द्वस्य सुकुमारपाद करोरुबहवांसकपोलगात्रम् चार्वायताच्छो नसतुल्यकर्ण शुभ्राननं कम्बुसुजाट्कण्ठं निगूढजात्रों प्रथितुङ्गवक्षस मावर्तनाभिं वलिवल्गूदरं च दिगम्बरं वक्तविकीर्णकेशं प्रलम्बबाहुं समरोत्तमाभं श्यामं सदापि च वयोङ्गलक्ष्म्य श्रीणामनोज्ञं रुचिरस्मितेन प्रत्युत्थितास्ते मुनयः श्वासनेभ्यः
तल्लक्ष्मणाज्ञा अपि गूढवर्षं स विष्णुरातो तिथ आगताय तस्मै सपर्यं शिरसा जहार ततो निवृत्त यबुधा स्त्रियोर्भका महासनेशोपविवेश पूजसा स संवृतस्तत्र महान् महीयस महर्षिराजर्षि देवर्षि संग व्रच्युतालं भगवन् यथेन्दु ग्रहर्च्यतारा निकरहि परितः प्रशान्तमासीनमकुण्ठमे दिशं मुनिं नृपो भागवतोऽभ्युपेत्य प्रणम्य मूर्ध्ना वहिता कृताञ्जलिर्नत्वा गिरासु नृत्यान्वपृच्छत्। परीक्षिदुवाच अहो अद्य वयं ब्रह्मन् सत्सेव्याः छत्रबन्धवः कृपया तिथिरूपेण भवद्भिस्तीर्थकाकृतः येषां संस्मरणात् पुंसां सद्यः शुध्यन्ति वै गृहा किं पुनर्दर्शनस्पर्शपादशौचासनादिभिः सान्निधत्ते महायोगिन पातकानि महान्त्यपि सद्यो नश्यन्ति वै पुंसां विष्णोरिव सुरेतराः अपि मे भगवान् प्रीतः कृष्णः पाण्डुसुतः प्रियः पैतृष्वसेयप्रीत्यर्थं तद्गोत्रस्यात्यबान्धवः अन्यथा ते व्यक्तिगतेर्दर्शनं नः कथं नृणां नितरां म्रियमाणानां संसिद्ध्यस्य वनीयसः अतः पृच्छामि संसिद्धिं योगिनां परमं गुरुं पुरुषस्येह यत् कार्यं म्रियमाणस्य सर्वथा यच्छोतव्यमथो जप्यं यत् कर्तव्यं नृभिः प्रभो स्मर्तव्यं भजनीयं वा ब्रूहि यद्वा विपर्ययं नूनं भगवतो ब्रह्मन् गृहेषु गृहमेधिनां न लक्ष्यते ह्यवस्थानमपि गोदोहनं क्वचित्। श्रुत्वाच एवमाभासितः पृष्टः सराज्ञा श्लेषणया गिरा प्रत्यभासतधर्मज्ञो भगवान् बादरायणी एवमाभासितः स्पृष्टः साराज्ञा श्लेषणया गिरा प्रत्यभासतधर्मज्ञो भगवान् बादरायणी। ओम जय जय श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादशसहस्रायां सहस्रां पारमहंस्यां संहितायां प्रथमस्कन्धे शुकागमनम् एकोनविंशोत्सवः श्रीबालकृष्णार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवत महापुराणं द्वितीयोस्कन्धः अथ प्रथमोऽध्यायः। ओम नमो भगवते वासुदेवाय। श्रीशुकुवाच वरीयानेसते प्रश्नः कृतो लोकहितं नृप आत्मवित्सम्मतः पुंसां श्रोतव्यादिषु यः परः। श्रोतव्यादीनि राजेन्द्राणां सन्ति सहस्रा अपश्यतात्ममात्मतत्त्वं गृहेषु गृहमेदिनां निद्राहिते वक्तं विभाजयन् च वा वह्या दिवाचार्थे हया राजन् कुटुम्बभरणेन वा देहपत्रकलात्रादि स्वात्मसैन्येषु सत्स्वभिः तेषां प्रमत्तोदनं पश्यन्नपि न पश्यति तस्मात् भारत सर्वात्मा भगवान् श्रोहरि श्रोतव्यः कीर्तव्यस्य स्मर्तव्यस्य छताभयम् एतावान् सांख्ययोगाभ्यां स्वधर्मपरिनिष्ठया जन्मलाभः परापुंसां मन्ते नारायणस्य प्रायण मुनियो राजन् निवृत्ता विधिसेधिता नैर्गुणस्तार्मन्ते स्म गुणानुकथने हरे इदं भागवतं नाम पुराणं ब्रह्मसंहितं अधीतवान् द्वापरादो पितृद्वयपायनाथं परिनिष्टोऽपि नैर्गुण्य उत्तमश्लोकलीलया गृहीतचेता राजस्य आख्यानं यदधीतवान् तदहं ते विधास्यामि महापुरुषको भवन् यस्य यशदधामासु शान्मुकुन्दे सति एतन्निर्विद्यमानानाम् अशततां कुतो भयम् योगिनां प्रणीतं हरे नामानुकीर्तं किं प्रमतस्य बहुभिः परोचिर्हायनायः वरं मुहूर्तं विदितं घटेत श्रेयसे यतः खट्वाङ्गो नाम राजर्षिर्ज्ञात्वे यत्तामिहायुषः मुहूर्तात् सर्वमुत्सृज्य गतवान् भयं हरिम् तावप्येतर्हि कौरव्यस्ताहं जीवतावधि उपकल्पय सत्सर्वं तावद्यत् साम्परायिकम् अंतकाले तु पुरुष आगते गतसाधुसः छिन्द्याद्यसङ्गशस्त्रेण स्पृह्यां देहेनु ये च तं गृहात् प्रविज्जितो धीरा पुण्यतीर्थजलपूता शौचो विविक्त आसीनो विधिवत् कल्पितास्ने अभ्यसेन मनसा शुद्ध्यं त्रिविध ब्रह्माचरं परं मनो यच्छेजितत्
श्वासो ब्रह्मबीजमविस्मरं नियच्छेद विषयेभ्योपशान् मनसा बुद्धिसारथि मनः कर्मभिराक्षिप्तं सुवार्थे धारयेद् धिया तत्रैका वैवं ध्यायेद् दव्यूच्छेन्नेन चेतसा मनोनिर्विषयं युक्ता ततः किञ्चिन्न स्मरेत् पदं तत्परमं विष्णुर्मनो यत्र विषीदति रजस्तमोभ्यामाक्षिप्तं मूढं विमूढं मन आत्मनः यच्छे धारणया धीरो हन्ति या तत्कृतं मलं यस्यां सन्धार्यमाणायां योगिनं भक्तिलक्षण आसम्पद्यते योग आश्रयं भद्रमीक्षतः। राजोवाच न सन्धार्यते ब्रह्मन् धारणा यत्र सम्मता यादृशी वा हरेदासु पुरुषस्य मनोमलं। श्रीशुकुवाच जितासनो जितश्वासो जितसङ्गो जितेन्द्रियः स्थूले भगवतो रूपे मनः सन्धारयेद्धियः विशेषस्तस्य देहोऽयं विस्तविषयसां देयात् यत्रेदं दृष्टे विश्वं भूतं भव्यं च भविष्यत् सत् आण्डकोशे शरीरेऽस्मिन् सप्तावरणसंयुते वैराजपुरुषो योऽसो भगवान् धारणाश्रयः पाताल्यमेतस्य हि पादमूलं पठन् त्रिपार्ष्णे प्रपते रसातलं महातलं वेस्तसुजोथगुल्फौ तलातलं वै पुरुषस्य जङ्घे द्वे जानुनि सुतलं विश्वमूर्तेरुरुद्वयं वितलं चातलं च महीतलं तज्जघनं महीपते नभस्थलं नाभिसरो गणन्ति उरस्थलं ज्योतिरनीकमस्य ग्रीवामहर्वदनं वै जनस्य ततो रराटिं विदुरादिपुंसः सत्यं तु शीर्षाणि सहस्रशीर्षणा इन्द्रादयो बृहव आसुरस्त्रा कर्णौ दिशा श्रोत्रमवश्य शब्दा न सत्यतस्त्रो परमस्य नाशे घ्राणुश्च गन्धो मुखमग्निरुद्धा द्यौरचक्षिणी चक्षुर्भूत्पतंग पक्ष्माणि विष्णोरहिणी उभे च तभ्रू विजिह्वा परमेष्ठिदिष्ण्य मापोषतालु रस एव जिह्वा छान्दस्यनन्तस्य शिरो गणन्ति द्रष्टा यमः स्नेहकलातु जानी हासो जनोन्मादकरी च माया दुरन्तसर्गो यदिपाङ्गमोच्छा व्रीडोत्तरोष्टोधर एव लोभो धर्मस्तनोद्धर्ममहो पथोस्य दृष्टं कस्तस्य मेढ्रो विषणौ च मित्रो कुच्छी समुद्रा गिरियोऽङ्गस्थि शङ्घानाद्योस्य नाड्योत तनोरुहाणि महीरुहाविश्य ततो नतनो नृपेन्द्र अनन्तवीर्य स्वसितं मातरिष्वा गतिर्वयः कर्म गुणप्रवाह ईशस्य केशान् यदुरम्बुवाहान् वासस्तु सन्ध्यां कुरुवर्य भूम्ना अव्यक्तमाहुर्हृदयं मनश्च सा चन्द्रमः सर्वविकारकोशः विज्ञानशक्तं महिमामनन्ति सर्वात्मनोऽन्तःकरणं गिरित्रम् आश्वासतर्युष्टगजानकानि सर्वे मृगः पशवः शोणिदेशे वयांसि तद्व्याकरणं विचित्रं मनुर्मनीषा मनुजा निवास गन्धर्वविद्याचरणाप्सरा सरस्वतीरसुरानीकवीर्य ब्रह्माननं छत्रभुजो महात्मा विडुरुरङ्घ्रिश्रितकृष्णवर्ण नानाविधा वेज्यगुणोपपन्नो द्रव्यात्मकः कर्मवितानयोगा इयान्नसावीश्वरविग्रहस्य यः सन्निवेशः कथितो मया सन्धार्यतेऽस्मिन् बहुस्तिष्ठविष्टे मनः स्वबुद्ध्या न यतोऽस्ति किञ्चित् सा सर्वधीर्विद्यनुभूत सर्व आत्मा यथा स्वप्नजनेक्षितैकः तं सत्यमानन्दनिधिं भजेत नान्यत्र सच्चेत यत् आत्मपातः। जय जय श्रीमद्भागवते महापुरुष संस्थान वर्णन प्रथमो स्वाहा श्रीबालकृष्णार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। बोले स्वामी जी महाराज की जय, बोले सद्गुरुदेव भगवान की जय। ओम नमो भगवते वासुदेवाय। श्रीशुकुवाच एवं पुराधारणयात्मयोनिं नष्टा स्मृतिं प्रत्यवरुद्धदुष्टा तथा ससरचेतममोघदृष्टिर्यथाप्ययात्राग्व्यवसाय बुद्धि साधस्य हि ब्रह्मण एष पन्थ यन्नाभिधाय रिधिर्पाते परिभ्रमस्तत्र न विन्दते यथा मायामये वासनया सयाना अतः कविर्नामसुया वदर्थ शादप्रमत्तो व्यवसाय बुद्धि सिद्धेन्यनार्थे नयते तत्र परिश्रमा तत्र समीक्षमाणा सत्यांशितो किं कसुको प्रयासे बहुवो सुसिद्धे उपवर्षणे किं सत्यञ्जलो किं पुरुधान्यवात्र्या दिक्कल्कलातो सति किं तु कूलैः चीराणि किं
ये स